श्रीसिद्धिविनायकाय नमः। अथ श्री हनुमत् अष्टोत्तर शतनाम स्तोत्र। ॐ रामदूतो रामभृत्यो रामचित्तापहारकः रामनामजपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृत्पद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसि रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्याञ्चितमहामणिः रामायणरसास्वाद स्रवत्सृपरिप्लुतः रामकोदण्डटङ्कार सहकारी महास्वनः रामसायुज्य साम्राज्य द्वारोद्घाटनकर्मकृत् रामपादाब्जनिष्यन्ति मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रैक पुरुषार्थकृतादरः रामायणमहाम्भोधि मथनोत्तसुधाघटः रामाख्यकामधुग्धोग्धा रामवक्त्रेन्दुसागरः रामचन्द्रकरस्पर्श द्रवच्छीतकरोपलः रामायणमहाकाव्य सूक्तिनिक्षिप्तमौक्तिकः रामायणमहारण्य विहाररतकेसरी रामपत्नेकपत्नीत्व सपत्नायितभक्तिमान् रामेङ्गितरहस्यज्ञो राममन्त्रप्रयोगवित् रामविक्रमवर्षतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविश्लेषदावाग्नि स्मनोद्यतनीरदः रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान् रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः रामाख्यानसमाश्वस्त सीतामानससंशयः रामसुग्रीवमैत्राख्यभ्य हव्यवाहेन्धनायितः रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः रामार्तिध्वंसनचण चूडामणिलसत्करः रामनामम मधुस्यन्दद् वदनाम्बुजशोभितः रामनाम प्रभावेण गोष्पदीकृतवारिभिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्त्येकसुलभ ब्रह्मचर्यव्रते स्थितः रामलक्ष्मणसंवाह कृतार्थीकृतदोर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहद्गुहः रामरावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजितयुद्ध लब्धव्रणकिणाङ्कितः रामब्रह्मानुसन्धान। विधिदीक्षाप्रदायकः। रामरावणसङ्ग्राम महाध्वरविधानकृत् रामनाम महारत्न निक्षेपमणिपेटकः। रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः। रामायणाख्यसौवर्ण पञ्जरस्थितसारिकः। रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः। रामसन्देशवर्षाम्बु वहन्नीलपयोधरः। रामराकाहिमकर ज्योत्स्नाधवलविग्रहः। रामसेवा महायज्ञ दीक्षितो रामजीवनः। रामप्राणो रामवित्तं रामायत्तकलेवरः। रामशोकाशोकवन भञ्जनोद्यतप्रभञ्जनः। रामप्रीतिवसन्तर्तु सूचकायितकोकिलः। रामकार्यार्थोपरोध दूरोत्सारणलम्पटः। रामायणसरोजस्थ हंसो रामहिते रतः। रामानुजक्रोधवहनि दग्धसुग्रीवरक्षकः। रामसौहार्दकल्पद्रु सुमोद्गमनदोहदः। रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः। रामब्रह्मनिदिध्यास निरतो रामवल्लभः। रामसीताख्ययुगल योजको राममानितः। रामसेनाग्रणी राम कीर्तिघोषणडिण्डिमः। रामेति द्व्यक्षराकार कवचावृत्तविग्रहः। रामायण महावृक्ष फलाशक्तकपीश्वरः। रामपादाश्रयान्वेषी विभीषणविचारवित्। राममाहात्म्यसर्वस्वं रामसद्गुणगायकः। रामजाया विषादाग्नि निर्दग्धरिपुसैनिकः। रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः। रामन्यस्तसमस्ताशो रामविश्वासभाजनं। रामप्रभावरचित शैत्यवालाग्निशोभितः। रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः। रामदक्षिणहस्ताब्ज मुकुटोद्भासिमस्तकः। रामश्रीवदनोद्भासि स्मितोत्पुलकमूर्तिमान्। रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः। इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम्नम् अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकं श्रीहनुमद्देवार्पणमस्तु। रामदूतो रामभृत्यो रामचित्तापहारकः रामनामजपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृत्पद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसि रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो। रामपूजनतत्परः। राममान्यो रामहृद्यो रामकृत्यपरायणः। रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः। रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः। रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः। रामायणमहामाला मध्याञ्चितमहामणिः। रामायणरसास्वाद स्रवत्सृपरिप्लुतः। रामकोदण्डटङ्कार सहकारि महास्वनः। रामसायुज्य साम्राज्य द्वारोद्घाटनकर्मकृत्। रामपादाब्जनिष्यन्दि मधुमाधुर्यलोलुपः। रामकैङ्कर्यमात्रैक पुरुषार्थकृतादरः। रामायणमहाम्भोधि मथनोत्तसुधाघटः। रामाख्यकामधुग्धोग्धा रामवक्त्रेन्दुसागरः। रामचन्द्रकरस्पर्श द्रवच्छीतकरोपलः। रामायणमहाकाव्य सूक्तिनिक्षिप्तमौक्तिकः। रामायणमहारण्य विहाररतकेसरी। रामपत्नेकपत्नीत्व सपत्नायितभक्तिमान्। रामेङ्गितरहस्यज्ञो राममन्त्रप्रयोगवित्। रामविक्रमवर्षतु पूर्वभूनीलनीरदः। रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः। रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः। रामविश्लेषदावाग्नि स्मनोद्यतनीरदः। रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान्। रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः। रामाख्यानसमाश्वस्त सीतामानससंशयः। रामसुग्रीवमैत्राख्यभ्य हव्यवाहेन्धनायितः। रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः। रामार्तिध्वंसनचण चूडामणिलसत्करः। रामनामम मधुस्यन्दद् वदनाम्बुजशोभितः। रामनाम प्रभावेण गोष्पदीकृतवारिधिः। रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः। रामश्रीमुखजीमूत वर्षणोन्मुखचातकः। रामभक्त्येकसुलभ ब्रह्मचर्यव्रते स्थितः। रामलक्ष्मणसंवाह कृतार्थीकृतदुर्युगः। रामलक्ष्मणसीताख्य त्रयीराजितहद्गुहः। रामरावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः। रामानुजेन्द्रजितयुद्ध लब्धव्रणकिणाङ्कितः। रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः। रामरावणसङ्ग्राम महाध्वरविधानकृत्। रामनाम महारत्न निक्षेपमणिपेटकः। रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः। रामायणाख्यसौवर्ण पञ्जरस्थितसारिकः। रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः। रामसन्देशवर्षाम्बु वहन्नीलपयोधरः। रामराकाहिमकर ज्योत्स्नाधवलविग्रहः। रामसेवा महायज्ञ दीक्षितो रामजीवनः। रामप्राणो रामवित्तं रामायत्तकलेवरः। रामशोकाशोकवन भञ्जनोद्यतप्रभञ्जनः। रामप्रीतिवसन्तर्तु सूचकायितकोकिलः। रामकार्यार्थोपरोध दूरोत्सारणलम्पटः। रामायणसरोजस्थ हंसो रामहिते रतः। रामानुजक्रोधवहनि दग्धसुग्रीवरक्षकः। रामसौहार्दकल्पद्रु सुमोद्गमनदोहदः। रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः। रामब्रह्मनिदिध्यास निरतो रामवल्लभः। रामसीताख्ययुगल योजको राममानितः। रामसेनाग्रणी राम कीर्तिघोषणडिण्डिमः। रामेति द्व्यक्षराकार कवचावृत्तविग्रहः। रामायण महावृक्ष फलाशक्तकपीश्वरः। रामपादाश्रयान्वेषी विभीषणविचारवित्। राममाहात्म्यसर्वस्वं रामसद्गुणगायकः। रामजायाविषादाग्नि निर्दग्धरिपुसैनिकः। रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः। रामन्यस्तसमस्ताशो रामविश्वासभाजनं। रामप्रभावरचित शैत्यवालाग्निशोभितः। रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः। रामदक्षिणहस्ताब्ज मुकुटोद्भासिमस्तकः। रामश्रीवदनोद्भासि स्मितोत्पुलकमूर्तिमान्। रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः। इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम्नम् अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकं श्रीहनुमद्देवार्पणमस्तु। रामदूतो रामभृत्यो रामचित्तापहारकः रामनामजपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृत्पद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसि रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्याञ्चितमहामणिः रामायणरसास्वाद स्रवत्सृपरिप्लुतः रामकोदण्डटङ्कार सहकारी महास्वनः रामसायुज्य साम्राज्य द्वारोद्घाटनकर्मकृत् रामपादाब्जनिष्यन्दी मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रैक पुरुषार्थकृतादरः रामायणमहाम्भोधि मथनोत्तसुधाघटः रामाख्यकामधुग्धोग्धा रामवक्त्रेन्दुसागरः। रामचन्द्रकरस्पर्श द्रवच्छीतकरोपलः। रामायण महाकाव्य सूक्तिनिक्षिप्तमौक्तिकः। रामायण महारण्य विहाररतकेसरी रामपत्नेकपत्नीत्व सपत्नायित भक्तिमान्। रामेङ्गितरहस्यज्ञो राममन्त्रप्रयोगवित्। रामविक्रमवर्षतु पूर्वभूनीलनीरदः। रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः। रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः। रामविश्लेषदावाग्नि स्मनोद्यतनीरदः। रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान्। रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः। रामाख्यानसमाश्वस्त सीतामानससंशयः। रामसुग्रीवमैत्राख्यभ्य हव्यवाहेन्धनायितः। रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः। रामार्तिध्वंसनचण चूडामणिलसत्करः। रामनामम मधुस्यन्दद् वदनाम्बुजशोभितः। रामनाम प्रभावेण गोष्पदीकृतवारिधिः। रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः। रामश्रीमुखजीमूत वर्षणोन्मुखचातकः। रामभक्त्येकसुलभ ब्रह्मचर्यव्रते स्थितः। रामलक्ष्मणसंवाह कृतार्थीकृतदोर्युगः। रामलक्ष्मणसीताख्य त्रयीराजितहद्गुहः। रामरावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः। रामानुजेन्द्रजितयुद्ध लब्धव्रणकिणाङ्कितः। रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः। रामरावणसङ्ग्राम महाध्वरविधानकृत्। रामनाम महारत्न निक्षेपमणिपेटकः। रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः। रामायणाख्यसौवर्ण पञ्जरस्थितसारिकः। रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः। रामसन्देशवर्षाम्बु वहन्नीलपयोधरः। रामराकाहिमकर ज्योत्स्नाधवलविग्रहः। रामसेवा महायज्ञ दीक्षितो रामजीवनः। रामप्राणो रामवित्तं रामायत्तकलेवरः। रामशोकाशोकवन भञ्जनोद्यतप्रभञ्जनः। रामप्रीतिवसन्तर्तु सूचकायितकोकिलः। रामकार्यार्थोपरोध दूरोत्सारणलम्पटः। रामायणसरोजस्थ हंसो रामहिते रतः। रामानुजक्रोधवहनि दग्धसुग्रीवरक्षकः। रामसौहार्दकल्पद्रु सुमोद्गमनदोहदः। रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः। रामब्रह्मनिदिध्यास निरतो रामवल्लभः। रामसीताख्ययुगल योजको राममानितः। रामसेनाग्रणी राम कीर्तिघोषणडिण्डिमः। रामेति द्व्यक्षराकार कवचावृत्तविग्रहः। रामायण महावृक्ष फलाशक्तकपीश्वरः। रामपादाश्रयान्वेषी विभीषणविचारवित्। राममाहात्म्यसर्वस्वं रामसद्गुणगायकः। रामजाया विषादाग्नि निर्दग्धरिपुसैनिकः। रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः रामन्यस्तसमस्ताशो रामविश्वासभाजनं रामप्रभावरचित शैत्यवालाग्निशोभितः रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः रामदक्षिणहस्ताब्ज मुकुटोद्भासि मस्तकः रामश्रीवदनोद्भासि स्मितोत्पुलकमूर्तिमान् रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम्नम् अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकं श्रीहनुमद्देवार्पणमस्तु। रामदूतो रामभृत्यो रामचित्तापहारकः रामनामजपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृत्पद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसि रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्याञ्चितमहामणिः रामायणरसास्वाद स्रवत्सृपरिप्लुतः रामकोदण्डटङ्कार सहकारी महास्वनः रामसायुज्य साम्राज्य द्वारोद्घाटनकर्मकृत् रामपादाब्जनिष्यन्ति मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रैक पुरुषार्थकृतादरः रामायणमहाम्भोधि मथनोत्तसुधाघटः रामाख्यकामधुग्धोग्धा रामवक्त्रेन्दुसागरः रामचन्द्रकरस्पर्श द्रवच्छीतकरोपलः रामायणमहाकाव्य सूक्तिनिक्षिप्तमौक्तिकः रामायणमहारण्य विहाररतकेसरी रामपत्नेकपत्नीत्व सपत्नायितभक्तिमान् रामेङ्गितरहस्यज्ञो राममन्त्रप्रयोगवित् रामविक्रमवर्षतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविश्लेषदावाग्नि स्मनोद्यतनीरदः रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान् रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः रामाख्यानसमाश्वस्त सीतामानससंशयः रामसुग्रीवमैत्राख्यभ्य। हव्यवाहेन्धना इतः रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः। रामार्तिध्वंसनचण चूडामणिलसत्करः रामनामम मधुस्यन्दद् वदनाम्बुजशोभितः। रामनाम प्रभावेण गोष्पदीकृतवारिधिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः। रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्त्येकसुलभ ब्रह्मचर्यव्रते स्थितः। रामलक्ष्मणसंवाह कृतार्थीकृतदुर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहद्गुहः। राम रावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजितयुद्ध लब्धव्रणकिणाङ्कितः। रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः राम रावणसङ्ग्राम महाध्वरविधानकृत्। रामनाम महारत्न निक्षेपमणिपेटकः रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः। रामायणाख्यसौवर्ण पञ्जरस्थितसारिकः रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः। रामसन्देशवर्षाम्बु वहन्नीलपयोधरः रामराकाहिमकर ज्योत्स्नाधवलविग्रहः। रामसेवा महायज्ञ दीक्षितो रामजीवनः रामप्राणो रामवित्तं रामायत्तकलेवरः। रामशोकाशोकवन भञ्जनोद्यतप्रभञ्जनः रामप्रीतिवसन्तर्तु सूचकायितकोकिलः। रामकार्यार्थोपरोध दूरोत्सारणलम्पटः रामायणसरोजस्थ हंसो रामहिते रतः। रामानुजक्रोधवहनि दग्धसुग्रीवरक्षकः रामसौहार्दकल्पद्रु सुमोद्गमनदोहदः। रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः रामब्रह्मनिदिध्यास निरतो रामवल्लभः। रामसीताख्ययुगल योजको राममानितः रामसेनाग्रणी राम कीर्तिघोषणडिण्डिमः। रामेति द्व्यक्षराकार कवचावृत्तविग्रहः रामायण महावृक्ष फलाशक्तकपीश्वरः। रामपादाश्रयान्वेषि विभीषणविचारवित् राममाहात्म्य सर्वस्वं रामसद्गुणगायकः। रामजाया विषादाग्नि निर्दग्धरिपुसैनिकः रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः। रामन्यस्तसमस्ताशो रामविश्वासभाजनं रामप्रभावरचित शैत्यवालाग्निशोभितः। रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः रामदक्षिणहस्ताब्ज मुकुटोद्भासिमस्तकः। रामश्रीवदनोद्भासि स्मितोत्पुलकमूर्तिमान् रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः। इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम्नम् अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः। भूयादभीष्टफलदं श्रद्धया पठतां नृणां। इह लोके परत्रापि रामसायुज्यदायकं श्रीहनुमद्देवार्पणमस्तु। रामदूतो रामभृत्यो रामचित्तापहारकः रामनामजपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृत्पद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसि रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्याञ्चितमहामणिः रामायणरसास्वाद स्रवत्सृपरिप्लुतः रामकोदण्डटङ्कार सहकारी महास्वनः रामसायुज्य साम्राज्य द्वारोद्घाटनकर्मकृत् रामपादाब्जनिष्यन्दी मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रैक पुरुषार्थकृतादरः रामायणमहाम्भोधि मथनोत्तसुधाघटः रामाख्यकामधुग्धोग्धा रामवक्त्रेन्दुसागरः रामचन्द्रकरस्पर्श द्रवच्छीतकरोपलः रामायणमहाकाव्य सूक्तिनिक्षिप्तमौक्तिकः रामायणमहारण्य विहाररतकेसरी रामपत्नेकपत्नीत्व सपत्नायितभक्तिमान् रामेङ्गितरहस्यज्ञो राममन्त्रप्रयोगवित् रामविक्रमवर्षतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविश्लेषदावाग्नि स्मनोद्यतनीरदः रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान् रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः रामाख्यानसमाश्वस्त सीतामानससंशयः रामसुग्रीवमैत्राख्यभ्य हव्यवाहेन्धनायितः रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः रामार्तिध्वंसनचण चूडामणिलसत्करः रामनामम मधुस्यन्दद् वदनाम्बुजशोभितः रामनाम प्रभावेण गोष्पदीकृतवारिधिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्त्येकसुलभ ब्रह्मचर्यव्रते स्थितः रामलक्ष्मणसंवाह कृतार्थीकृतदोर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहद्गुहः रामरावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजितयुद्ध लब्धव्रणकिणाङ्कितः रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः। रामरावणसङ्ग्राम महाध्वरविधानकृत् रामनाम महारत्न निक्षेपमणिपेटकः। रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः। रामायणाख्यसौवर्ण पञ्जरस्थितसारिकः। रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः। रामसन्देशवर्षाम्बु वहन्नीलपयोधरः। रामराकाहिमकर ज्योत्स्नाधवलविग्रहः। रामसेवा महायज्ञ दीक्षितो रामजीवनः। रामप्राणो रामवित्तं रामायत्तकलेवरः। रामशोकाशोकवन भञ्जनोद्यतप्रभञ्जनः। रामप्रीतिवसन्तर्तु सूचकायितकोकिलः। रामकार्यार्थोपरोध दूरोत्सारणलम्पटः। रामायणसरोजस्थ हंसो रामहिते रतः। रामानुजक्रोधवहनि दग्धसुग्रीवरक्षकः। रामसौहार्दकल्पद्रु सुमोद्गमनदोहदः। रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः। रामब्रह्मनिदिध्यास निरतो रामवल्लभः। रामसीताख्ययुगल योजको राममानितः। रामसेनाग्रणी राम कीर्तिघोषणडिण्डिमः। रामेति द्व्यक्षराकार कवचावृत्तविग्रहः। रामायण महावृक्ष फलाशक्तकपीश्वरः। रामपादाश्रयान्वेषी विभीषणविचारवित्। राममाहात्म्यसर्वस्वं रामसद्गुणगायकः। रामजाया विषादाग्नि निर्दग्धरिपुसैनिकः। रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः। रामन्यस्तसमस्ताशो रामविश्वासभाजनं। रामप्रभावरचित शैत्यवालाग्निशोभितः। रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः। रामदक्षिणहस्ताब्ज मुकुटोद्भासिमस्तकः। रामश्रीवदनोद्भासि स्मितोत्पुलकमूर्तिमान्। रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः। इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम्नम् अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकं श्रीहनुमद्देवार्पणमस्तु। रामदूतो रामभृत्यो रामचित्तापहारकः रामनामजपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृत्पद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसि रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो। रामपूजनतत्परः। राममान्यो रामहृद्यो रामकृत्यपरायणः। रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः। रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः। रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः। रामायणमहामाला मध्याञ्चितमहामणिः। रामायणरसास्वाद स्रवत्सृपरिप्लुतः। रामकोदण्डटङ्कार सहकारी महास्वनः। रामसायुज्य साम्राज्य द्वारोद्घाटनकर्मकृत्। रामपादाब्जनिष्यन्दी मधुमाधुर्यलोलुपः। रामकैङ्कर्यमात्रैक पुरुषार्थकृतादरः। रामायणमहाम्भोधि मथनोत्तसुधाघटः। रामाख्यकामधुग्धोग्धा रामवक्त्रेन्दुसागरः। रामचन्द्रकरस्पर्श द्रवच्छीतकरोपलः। रामायणमहाकाव्य सूक्तिनिक्षिप्तमौक्तिकः। रामायणमहारण्य विहाररतकेसरी। रामपत्नेकपत्नीत्व सपत्नायितभक्तिमान्। रामेङ्गितरहस्यज्ञो राममन्त्रप्रयोगवित्। रामविक्रमवर्षतु पूर्वभूनीलनीरदः। रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः। रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः। रामविश्लेषदावाग्नि स्मनोद्यतनीरदः। रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान्। रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः। रामाख्यानसमाश्वस्त सीतामानससंशयः। रामसुग्रीवमैत्राख्यभ्य हव्यवाहेन्धनायितः। रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः। रामार्तिध्वंसनचण चूडामणिलसत्करः। रामनामम मधुस्यन्दद् वदनाम्बुजशोभितः। रामनाम प्रभावेण गोष्पदीकृतवारिधिः। रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः। रामश्रीमुखजीमूत वर्षणोन्मुखचातकः। रामभक्त्येकसुलभ ब्रह्मचर्यव्रते स्थितः। रामलक्ष्मणसंवाह कृतार्थीकृतदुर्युगः। रामलक्ष्मणसीताख्य त्रयीराजितहद्गुहः। रामरावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः। रामानुजेन्द्रजितयुद्ध लब्धव्रणकिणाङ्कितः। रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः। रामरावणसङ्ग्राम महाध्वरविधानकृत्। रामनाम महारत्न निक्षेपमणिपेटकः। रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः। रामायणाख्यसौवर्ण पञ्जरस्थितसारिकः। रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः। रामसन्देशवर्षाम्बु वहन्नीलपयोधरः। रामराकाहिमकर ज्योत्स्नाधवलविग्रहः। रामसेवा महायज्ञ दीक्षितो रामजीवनः। रामप्राणो रामवित्तं रामायत्तकलेवरः। रामशोकाशोकवन भञ्जनोद्यतप्रभञ्जनः। रामप्रीतिवसन्तर्तु सूचकायितकोकिलः। रामकार्यार्थोपरोध दूरोत्सारणलम्पटः। रामायणसरोजस्थ हंसो रामहिते रतः। रामानुजक्रोधवहनि दग्धसुग्रीवरक्षकः। रामसौहार्दकल्पद्रु सुमोद्गमनदोहदः। रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः। रामब्रह्मनिदिध्यास निरतो रामवल्लभः। रामसीताख्ययुगल योजको राममानितः। रामसेनाग्रणी राम कीर्तिघोषणडिण्डिमः। रामेति द्व्यक्षराकार कवचावृत्तविग्रहः। रामायण महावृक्ष फलाशक्तकपीश्वरः। रामपादाश्रयान्वेषी विभीषणविचारवित्। राममाहात्म्यसर्वस्वं रामसद्गुणगायकः। रामजायाविषादाग्नि निर्दग्धरिपुसैनिकः। रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः। रामन्यस्तसमस्ताशो रामविश्वासभाजनं। रामप्रभावरचित शैत्यवालाग्निशोभितः। रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः। रामदक्षिणहस्ताब्ज मुकुटोद्भासिमस्तकः। रामश्रीवदनोद्भासि स्मितोत्पुलकमूर्तिमान्। रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः। इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम्नम् अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि रामसायुज्यदायकं श्रीहनुमद्देवार्पणमस्तु। रामदूतो रामभृत्यो रामचित्तापहारकः रामनामजपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृत्पद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसि रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्याञ्चितमहामणिः रामायणरसास्वाद स्रवत्सृपरिप्लुतः रामकोदण्डटङ्कार सहकारी महास्वनः रामसायुज्य साम्राज्य द्वारोद्घाटनकर्मकृत् रामपादाब्जनिष्यन्ति मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रैक पुरुषार्थकृतादरः रामायणमहाम्भोधि मथनोत्तसुधाघटः रामाख्यकामधुग्धोग्धा रामवक्त्रेन्दुसागरः। रामचन्द्रकरस्पर्श द्रवच्छीतकरोपलः रामायण महाकाव्य सूक्तिनिक्षिप्तमौक्तिकः रामायण महारण्य विहाररतकेसरी रामपत्नेकपत्नीत्व सपत्नायितभक्तिमान् रामेङ्गितरहस्यज्ञो राममन्त्रप्रयोगवित् रामविक्रमवर्षतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविश्लेषदावाग्नि श्मनोद्यतनीरदः रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान् रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः रामाख्यानसमाश्वस्त सीतामानससंशयः रामसुग्रीवमैत्राख्यभ्य हव्यवाहेन्धनायितः रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः रामार्तिध्वंसनचण चूडामणिलसत्करः रामनामम मधुस्यन्दद् वदनाम्बुजशोभितः रामनाम प्रभावेण गोष्पदीकृतवारिधिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्त्येकसुलभ ब्रह्मचर्यव्रते स्थितः रामलक्ष्मणसंवाह कृतार्थीकृतदोर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहद्गुहः रामरावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजितयुद्ध लब्धव्रणकिणाङ्कितः रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः रामरावणसङ्ग्राम महाध्वरविधानकृत् रामनाम महारत्न निक्षेपमणिपेटकः रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः रामायणाख्यसौवर्ण पञ्जरस्थितसारिकः रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः रामसन्देशवर्षाम्बु वहन्नीलपयोधरः रामराकाहिमकर ज्योत्स्नाधवलविग्रहः रामसेवा महायज्ञ दीक्षितो रामजीवनः रामप्राणो रामवित्तं रामायत्तकलेवरः रामशोकाशोकवन भञ्जनोद्यतप्रभञ्जनः रामप्रीतिवसन्तर्तु सूचकायितकोकिलः रामकार्यार्थोपरोध दूरोत्सारणलम्पटः रामायणसरोजस्थ हंसो रामहिते रतः रामानुजक्रोधवहनि दग्धसुग्रीवरक्षकः रामसौहार्दकल्पद्रु सुमोद्गमनदोहदः रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः रामब्रह्मनिदिध्यास निरतो रामवल्लभः रामसीताख्ययुगल योजको राममानितः रामसेनाग्रणी राम कीर्तिघोषणडिण्डिमः रामेति द्व्यक्षराकार कवचावृत्तविग्रहः रामायण महावृक्ष फलाशक्तकपीश्वरः रामपादाश्रयान्वेषि विभीषणविचारवित् राममाहात्म्य सर्वस्वं रामसद्गुणगायकः रामजाया विषादाग्नि निर्दग्धरिपुसैनिकः। रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः रामन्यस्तसमस्ताशो रामविश्वासभाजनं रामप्रभावरचित शैत्यवालाग्निशोभितः रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः रामदक्षिणहस्ताब्ज मुकुटोद्भासि मस्तकः रामश्रीवदनोद्भासि स्मितोत्पुलकमूर्तिमान् रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम्नम् अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इहलोके परत्रापि रामसायुज्यदायकं श्रीहनुमद्देवार्पणमस्तु। रामदूतो रामभृत्यो रामचित्तापहारकः रामनामजपासक्तो रामकीर्तिप्रचारकः रामालिङ्गनसौख्यज्ञो रामविक्रमहर्षितः रामबाणप्रभावज्ञो रामसेवाधुरन्धरः रामहृत्पद्ममार्तण्डो रामसङ्कल्पपूरकः रामामोदितवाग्वृत्तिः रामसन्देशवाहकः रामतारकगुह्यज्ञो रामाह्लादनपण्डितः रामभूपालसचिवो रामधर्मप्रवर्तकः रामानुजप्राणदाता रामभक्तिलतासुमं रामचन्द्रजयाशंसि रामधैर्यप्रवर्धकः रामप्रभावतत्त्वज्ञो रामपूजनतत्परः राममान्यो रामहृद्यो रामकृत्यपरायणः रामसौलभ्यसंवेत्ता रामानुग्रहसाधकः रामार्पितवचश्चित्त देहवृत्तिप्रवर्तितः रामसामुद्रिकाभिज्ञो रामपादाब्जषट्पदः रामायणमहामाला मध्याञ्चितमहामणिः रामायणरसास्वाद स्रवत्सृपरिप्लुतः रामकोदण्डटङ्कार सहकारी महास्वनः रामसायुज्य साम्राज्य द्वारोद्घाटनकर्मकृत् रामपादाब्जनिष्यन्ति मधुमाधुर्यलोलुपः रामकैङ्कर्यमात्रैक पुरुषार्थकृतादरः रामायणमहाम्भोधि मथनोत्तसुधाघटः रामाख्यकामधुग्धोग्धा रामवक्त्रेन्दुसागरः रामचन्द्रकरस्पर्श द्रवच्छीतकरोपलः रामायणमहाकाव्य सूक्तिनिक्षिप्तमौक्तिकः रामायणमहारण्य विहाररतकेसरी रामपत्नेकपत्नीत्व सपत्नायितभक्तिमान् रामेङ्गितरहस्यज्ञो राममन्त्रप्रयोगवित् रामविक्रमवर्षतु पूर्वभूनीलनीरदः रामकारुण्यमार्तण्ड प्रागुद्यदरुणायितः रामराज्याभिषेकाम्बु पवित्रीकृतमस्तकः रामविश्लेषदावाग्नि स्मनोद्यतनीरदः रामायणवियद्गङ्गा कल्लोलायितकीर्तिमान् रामप्रपन्नवात्सल्य व्रततात्पर्यकोविदः रामाख्यानसमाश्वस्त सीतामानससंशयः रामसुग्रीवमैत्राख्यभ्य। हव्यवाहेन्धना इतः रामाङ्गुलीयमाहात्म्य समेधितपराक्रमः। रामार्तिध्वंसनचण चूडामणिलसत्करः रामनामम मधुस्यन्दद् वदनाम्बुजशोभितः। रामनाम प्रभावेण गोष्पदीकृतवारिभिः रामौदार्यप्रदीपार्चिर्वर्धकस्नेहविग्रहः। रामश्रीमुखजीमूत वर्षणोन्मुखचातकः रामभक्त्येकसुलभ ब्रह्मचर्यव्रते स्थितः। रामलक्ष्मणसंवाह कृतार्थीकृतदुर्युगः रामलक्ष्मणसीताख्य त्रयीराजितहद्गुहः। राम रावणसङ्ग्राम वीक्षणोत्फुल्लविग्रहः रामानुजेन्द्रजितयुद्ध लब्धव्रणकिणाङ्कितः। रामब्रह्मानुसन्धान विधिदीक्षाप्रदायकः राम रावणसङ्ग्राम महाध्वरविधानकृत्। रामनाम महारत्न निक्षेपमणिपेटकः रामताराधिपज्योत्स्ना पानोन्मत्तचकोरकः। रामायणाख्यसौवर्ण पञ्जरस्थितसारिकः रामवृत्तान्तविध्वस्त सीताहृदयशल्यकः। रामसन्देशवर्षाम्बु वहन्नीलपयोधरः रामराकाहिमकर ज्योत्स्नाधवलविग्रहः। रामसेवा महायज्ञ दीक्षितो रामजीवनः रामप्राणो रामवित्तं रामायत्तकलेवरः। रामशोकाशोकवन भञ्जनोद्यतप्रभञ्जनः रामप्रीतिवसन्तर्तु सूचकायितकोकिलः। रामकार्यार्थोपरोध दूरोत्सारणलम्पटः रामायणसरोजस्थ हंसो रामहिते रतः। रामानुजक्रोधवहनि दग्धसुग्रीवरक्षकः रामसौहार्दकल्पद्रु सुमोद्गमनदोहदः। रामेषु गतिसंवेत्ता रामजैत्ररथध्वजः रामब्रह्मनिदिध्यास निरतो रामवल्लभः। रामसीताख्ययुगल योजको राममानितः रामसेनाग्रणी राम कीर्तिघोषणडिण्डिमः। रामेति द्व्यक्षराकार कवचावृत्तविग्रहः रामायण महावृक्ष फलाशक्तकपीश्वरः। रामपादाश्रयान्वेषि विभीषणविचारवित् राममाहात्म्यसर्वस्वं रामसद्गुणगायकः। रामजाया विषादाग्नि निर्दग्धरिपुसैनिकः रामकल्पद्रुमूलस्थो रामजीमूतवैद्युतः। रामन्यस्तसमस्ताशो रामविश्वासभाजनं रामप्रभावरचित शैत्यवालाग्निशोभितः। रामभद्राश्रयोपात्त धीरोदात्तगुणाकरः रामदक्षिणहस्ताब्ज मुकुटोद्भासिमस्तकः। रामश्रीवदनोद्भासि स्मितोत्पुलकमूर्तिमान् रामब्रह्मानुभूत्याप्त पूर्णानन्दनिमज्जितः। इतीदं रामदूतस्य वायुसूनोर्महात्मनः रामनामाङ्कितं नाम्नम् अष्टोत्तरशतं शुभं प्रसादादाञ्जनेयस्य देशिकानुग्रहेण च रचितं स्वामिनाथेन कार्यकारेण भक्तितः भूयादभीष्टफलदं श्रद्धया पठतां नृणाम् इह लोके परत्रापि। रामसायुज्यदायकं श्रीहनुमद्देवार्पणमस्तु।